गणेशाय नमः। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तामासु स्मरे नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयकृष्णपिङ्गाक्ष गजवक्र चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तम इन्द्रराजेन्द्रं धूम्रवर्णं तथाष्टकं नवम भालचन्द्रं च दशम तु विनायकम् एकादशम गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिस्सन्देहे पठेत् जनं न च विघ्नं भयं तस्य सर्वसिद्धिकर प्रभो। विद्यार्थी लभते विद्या धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेत गणपति स्तोत्रं षड्भिर्मासो फल लभेत संसारेण सिद्धि च लभते नात्र संशयः। अष्टभ्य ब्राह्मणे च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे शङ्करनाशनं श्रीगणेशस्तोत्रसम्पूर्णम्।